ओम श्रौत्रार्हन्ति चणैर्वन्मैर्महर्षिभिरहर्तिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते तुदादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे सप्तमः पाठः गतपाठः प्रवृत्तः। अस्य सप्तमस्य पाठस्य आरम्भे तावत् स्फुर इति धातुगतः कश्चन विचारः कृतः। तत्र स्फुरस्फुलसञ्चलने इति सञ्चलनार्थे एतद्धातुद्वयं पठितं। तत्र स्फुर इत्यत्र अदुपधत्वेनापि एतं धातुं केचन पठन्ति स्फर इति रूपेण। ततः अत्र विशेषः स्फुरति स्फुलत्योर्निर्निविभ्यः इत्यनेन सूत्रेण दृष्टः। षत्वं वा स्यात् इति सूत्रस्यास्य अस्माभिः अर्थः दृष्टः। निष्फुरति निस्फुरति इत्यादीनि उदाहरणानि च चिन्तितानि। ततः स्फुटचुडब्रुडक्रुडभृडनिमज्जने गुरी उद्यमने णुस्तवने धूविधूनने पुरीषोत्सर्गे ध्रुगतिस्थैर्ययोः तत्र ध्रुव इत्यपि पाठान्तरं वर्तते। कुं शब्दे पृङ्व्यायामे मृङ् प्राणत्यागे इति एते धातवः पठिताः। तत्र मृङ् प्राणत्यागे इत्यस्य धातोः विषये आत्मनेपदव्यवस्था काचित् पठिता। म्रियतेर्लुङ्लिङोश्च इत्यनेन सूत्रेण। तत्र तस्य सूत्रस्य अर्थः दृष्टः। लुङ्लिङोः शितश्च प्रकृतिभूतान् मृङ्ः तं स्यात् न अन्यत्र इति इत्थं स्वरार्थम् इत्युक्तम्। ततः म्रियते ममारममर्थ मम्रिव मर्तासि मरिष्यति मृषिष्ठ अमृत। नाम तत्र तत्र सत्सु निमित्तेषु आत्मनेपदप्रत्ययविधानम् अस्माभिः दृष्टं। क्वचित् परस्मैपदविधानमपि दृष्टं। ततः सप्तधातवः परस्मैपदिनः इतः अग्रे पठिष्यन्ते इति कृत्वा रिपि गतौ नाम गत्यर्थकत्वेन एतद्धातुद्वयम् अस्माभिः पठितं। रि अपि च पि। तत्र उक्तं यत् लघुपदगुणात् अन्तरङ्गत्वात् इयङ् इति अस्माभिः तत्र दृष्टं। रियति पियति रेता पेता इत्यादीनि च उदाहरणानि साधितानि। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। ऋदन्तत्वात् भारद्वाजमतेऽपि नेडित्याह ममर्थेति मम्रिवेति क्रादिनियमादिट् मर्ता ऋद्धनोः स्ये इति इडं मत्वा आह मरिष्यतीति रिपि गतौ इति द्वाविमौ अनिटौ ननु शे कृते तिपमाश्रित्य इकारस्य परत्वा लघुपदगुणः स्यात् इत्यत आह अन्तरङ्गत्वादियङ् इति तत्र एतावत् पर्यन्तं वयं व्याख्याभागमपि पठितवन्तः। ततः अग्रिमः धातुः अधुना अस्माभिः पठनीयो वर्तते। अग्रे धातुः भवति मूले धिधारणे इति अस्य धातोः रूपाणि वदेम। तत्र
धियति धियतः धियन्ति नाम तदेव यङादेशः अत्रापि स्मर्तव्यः अचिष्णुधातुभ्रुवान् योर्यङ्वणु इत्यनेन। धियसि धियथः धियथ धियामि धियावः धियामः लिटि तत्र दिधाय दिधाय दिधियतुः दिधियुः नैव दिधाय दिधाय दिध्यतुः दिथ्युः दिधयिथ दिधेथ दिध्यतुः दिथ्य दिधाय दिधय दिध्यिव दिद्धिम लिटि धेता धेतारौ धेतारः धेतासि धेतास्थः धेतास्थ धेतास्मि धेतास्वः धेतास्मः लृटि धेष्यति धेष्यतः धेष्यन्ति धेष्यसि धेष्यथः धेष्यथ धेष्यामि धेष्यावः धेष्यामः लोटि धियतु धियतात धियतां धियन्तु धिय धियतात धियतं धियत धियानि धियाव धियाम लङि अधियत् अधीयताम् अधीयन् अधीयः अधीयतम् अधीयत अधियम् अधियाव अधियाम विधिलिङि धियेत् धियेतां धियेयुः धियेः धियेतं धियेत धियेयं धियेव धियेम आशिलिङि धियात् धियास्तां धियासुः धियाः धियास्तं धियास्त धियासं धियास्व धियास्म लुङि अधैषीत् अधैषीत् अधैष्टाम् अधैषुः अधैषीः अधैष्टम् अधैष्ट अधैषम् अधैष्व अधैष्म लृङि अधेष्यत् अधेष्यताम् अधेष्यन् अधेष्यः अधेष्यतम् अधेष्यत अधेष्यम् अधेष्याव अधेष्याम अग्रे धातुः भवति क्षि निवासगत्योः निवासार्थे गत्यर्थे च अयं धातुः भवति तत्र लिटि लटि क्षियति क्षियतः क्षियन्ति क्षियसि क्षियथः क्षियथ क्षियामि क्षियावः क्षियामः लिटि चिक्षाय चिक्षियतुः चिक्षियुः चिक्षियथ चिक्षेथ चिक्षियथुः चिक्षिय चिक्षाय चिक्षय चिक्षीव चिक्षीम लुटि क्षेता क्षेतारौ क्षेतारः क्षेतासि क्षेतास्थः क्षेतास्थ क्षेतास्मि क्षेतास्वः क्षेतास्मः लृटि क्षेष्यति क्षेष्यतः क्षेष्यन्ति क्षेष्यसि क्षेष्यथः क्षेष्यथ क्षेष्यामि क्षेष्यावः क्षेष्यामः लोटि क्षियतु क्षियतात् क्षियतां क्षियन्तु क्षिय क्षियतात् क्षियतं क्षियत क्षियाणि क्षियाव क्षियाम लङि अक्षियत् अक्षियताम् अक्षियन् अक्षियः अक्षियतम् अक्षियत अक्षियम् अक्षियाव अक्षियाम विधिलिङि क्षियेत् क्षियेया क्षियेत् क्षियेतां क्षियेयुः क्षियेः क्षियेतं क्षियेत क्षियेयं क्षियेव क्षियेम आशिलिङि क्षियात् क्षियास्तां क्षियासुः क्षियाः क्षियास्तं क्षियास्त क्षियासं क्षियास्व क्षियास्म लुङि अक्षैषीत् अक्षैष्टाम् अक्षैषुः अक्षैषीः अक्षैष्टम् अक्षैष्ट अक्षैषम् अक्षैष्व अक्षैष्म लृङि अक्षेष्यत् अक्षेष्यताम् अक्षेष्यन् अक्षेष्यः अक्षेष्यतम् अक्षेष्यत अक्षेष्यम् अक्षेष्याव अक्षेष्याम सम्यक् ततः अग्रे भवति शू प्रेरणे प्रेरणार्थकः धातुः भवति तस्य रूपद्वयं मूले दृश्यते सुवति सविता तत्र लटि अत्र उमङादेशः भवति शोपदेशश्च अयं धातुः धात्वादेशः सः इति स्मर्तव्यं सुवति सुवतः सुवन्ति सुवसि सुवत्थः सुवथ सुवामि सुवावः सुवामः लिटि सुषाव सुषुवतुः सुषुवुः सुषुविथ सुषुवथुः सुषुव सुषाव सुषव सुषुविव सुषुविम लुटि सविता सवितारौ सवितारः सवितासि सवितास्थः सवितास्थ सवितास्मि सवितास्वः सवितास्मः लृटि सविष्यति सविष्यतः सविष्यन्ति सविष्यसि सविष्यथः सविष्यथ सविष्यामि सविष्यावः सविष्यामः लोटि सुवतु सुवतात् सुवतां सुवन्तु सुव सुवतात् सुवतं सुवत सुवानि सुवाव सुवामः लङि असुवत् असुवताम् असुवन् असुवः असुवतम् असुवत असुवम् असुवाव असुवामः
सम्यक् विधिलिङ्गि तत्र सुवेत् सुवेत् सुवेतां सुवेयुः सुवेः सुवेतं सुवेत सुवेयं सुवेव सुवेम आशीर्लिङ्गि सूयात् सूयास्तां सूयासुः सूयाः सूयास्तं सूयास्त सूयासं सूयास्व सूयास्म लुङि असावीत् असाविष्टाम् असाविषुः असावीः असाविष्टम् असाविष्ट असाविषम् असाविश्व असाविष्म लृङि असविष्यत् असविष्यताम् असविष्यन् असविष्यः असविष्यतम् असविष्यत असविष्यम् असविष्याव असविष्याम ततः अग्रे धातुः भवति कृविक्षेपे व्याख्याता अपि कथयति कृविक्षेपे कथयति दीर्घान्तो यन्सेट् तस्य मूले किरति किरतः इति रूपं दत्तं व्याख्याता कथयति किरति इति ऋतधातोः इति इत्त्वं रपरत्वम् अतः लटि कथं किरति किरतः किरन्ति किरसि किरथः किरथ किरामि किरावः किरामः सम्यक् ततः व्याख्याता कथयति चकारतु नाम लिटि कथयति चकार चकरतुः कथयति कित्वेपि ऋच्छेद्धृताम् इति गुणः इति भावः अतः तदेव चकार चकरतुः चकरुः चकरिथ चकरथुः चकर चकार चकर चकरिव चकरिम सम्यक् लुटि मूले उच्यते करिता करीता व्याख्याता स्मारयति वृतो वा इति मत्वा आह करिता करीता तर्हि इटः ह्रस्वभावपक्षे करिता करितारौ करितारः करितासि करितास्थः करितास्थः करितास्मि करितास्वः करितास्मः दीर्घपक्षे करीता करीतारौ करीतारः करीतासि करीतास्थः करीतास्थ करीतास्मि करीतास्वः करीतास्मः सम्यक् ततः अग्रे तत्र विशेषः कश्चन वक्ष्यते परन्तु ततः पूर्वम् अन्यानि रूपाणि अपि कथयामः अस्तु लुटि अस्माभिः रूपाणि उक्तानि इदानीं लृटि रूपाणि कथयिष्यामः ततः तत्र इटः ह्रस्वपक्षे करिष्यति करिष्यतः करिष्यन्ति करिष्यसि करिष्यथः करिष्यथः करिष्यामि करिष्यावः करिष्यामः दीर्घपक्षे इटः दीर्घपक्षे करिष्यति करिष्यतः करिष्यन्ति करिष्यसि करिष्यथः करिष्यथ करिष्यामि करिष्यावः करिष्यामः सम्यक् ततः लोटि किरतु किरतात् किरतां किरन्तु किरकिरतात् किरतं किरत किराणि किराव किराम लङि अकिरत् अकिरताम् अकिरन् अकिरः अकिरतम् अकिरत अकिरम् अकिराव अकिराम विधिलिङि किरेत् किरेतां किरेयुः किरेः किरेतं किरेत किरेयं किरेव किरेम सम्यक् आशीर्लिङि तत्र कीर्यात् इति रूपं दत्तम् अस्ति एवं खलु हलिच इत्यनेन दीर्घः भविष्यति ऋत इद्धातोः इत्यनेन इत्त्वं विधाय कीर्यात् कीर्यास्तां कीर्यासुः कीर्याः कीर्यास्तं कीर्यास्त कीर्यासं कीर्यास्व कीर्यास्म सम्यक् लुङि तत्र अकारीत् इति रूपं दत्तमस्ति अकारीत् अकारिष्टाम् अकारिषुः अकारीः अकारिष्टम् अकारिष्ट अकारिषम् अकारिष्व अकारिष्म सिजिवृद्धिः परस्मैपदेषु इत्यनेन वृद्धिः भवति लृङि पुनः वृतो वा इति स्मर्तव्यम् अतः इटः ह्रस्वपक्षे तु अकरिष्यत् अकरिष्यताम् अकरिष्यन् अकरिष्यः अकरिष्यतम् अकरिष्यत अकरिष्यम् अकरिष्याव अकरिष्याम दीर्घपक्षे अकरीष्यत् अकरीष्यताम् अकरीष्यन् अकरीष्यः अकरीष्यतम् अकरीष्यत अकरीष्यम् अकरीष्याव अकरीष्याम इति इमानि रूपाणि तत्र भवन्ति सम्यक् अग्रे अत्र कश्चन विशेषः उच्यते सूत्रमस्ति किरतौ लवने
इति किरतौ इति सप्तम्यन्तं वर्तते, सप्तमी विभक्तेः एकवचनान्तं वर्तते। लवने इत्यपि सप्तम्यन्तं वर्तते। आहत्य द्वे पदे अस्मिन् सूत्रे भवतः। तत्र व्याख्याता कथयति उपादिति, मूले सूत्रार्थः कृतः खलु। उपात् किरतः सुडागमः स्यात् छेदे अर्थे, लवनं नाम छेदः। व्याख्याता कथयति उपात् नाम कुतः अयमर्थः अत्र लब्धो भवति इत्येतस्मिन् विषये उच्यते। उपात् प्रतियत्नवैकृतवाक्याध्याहारेषु इत्यतः उपात् इति आयाति। इत्यतस्तदनुवृत्तेरिति भावः। सुडागमः इति सः अर्थः कुतः आगतः तदपि व्याख्याता कथयति। सुट्कात् पूर्वः इत्यतस्तदनुवृत्तेरिति भावः। अडभ्यासव्यवायेऽपि इति वार्तिकं सुट्कात् पूर्वः इति अनुवृत्तिलभ्यम्। नैव एतत् अग्रे वार्तिकविषये उच्यते। एवं चेत् सुटि सति तत्र उपस्किरति इति रूपं भवति। उपस्किरति, उपस्किरतः, उपस्किरन्ति इति अत्र कश्चन विशेषः भवति। एवं खलु, किरतौ लवने इति सूत्रगतः अयं विशेषः। नाम कर्तनं करोति इति भावः, लवनार्थः तत्र भवति, न तु विक्षेपार्थः। समीचीनं। व्याख्याता अग्रे कथयति अडभ्यासव्यवायेऽपि इति वार्तिकं, मूले वार्तिकमस्ति एकं, पश्यामः। अडभ्यासव्यवायेऽपि सुट्कात् पूर्वः इति वक्तव्यम्। एवमस्ति, नाम ककारात् पूर्वमागत्य सुट् तिष्ठति। यदा अटा अपि च अभ्यासेन व्यवायः कृतः भवति, व्यवधानं कृतं भवति। कयोः मध्ये? उप अपि च धातुः यः वर्तते तयोः मध्ये। एवं खलु। सुट्कात् पूर्वः इति अनुवृत्तिलभ्यम् इत्युक्तम्। अतः रूपम् उपास्किरत्, उपचस्कार। उपास्किरत् इत्यत्र अडागमः भवति, नाम लङ्लकारः अयम्। अतः अडाव्यवधानम् अस्ति चेदपि ककारात् पूर्वमेव सुडागमः भवति। तदेव अडभ्यासव्यवायेऽपि, तर्हि अभ्यासव्यवधाने सति अस्ति उपचस्कार, तर्हि अत्र ककारात् पूर्वं सकारः भवति, उपचस्कार। अतः विशेषः अस्ति, अयं विशेषः क्वचित् प्रयोगवेलायां व्यवहर्तुं शक्यः। समीचीनम्। आम्, ततः तत्र अग्रे भवति सूत्रं हिंसायां प्रतेश्च। सुड्विषयकमेव इदं सूत्रं वर्तते। हिंसायाम् इति सप्तम्यन्तं, प्रतेः इति च तत्र नाम पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। प्रकृतसूत्रं प्रति अपि तदेव उपात् प्रतियत्नवैकृतवाक्याध्याहारेषु इति सूत्रात् उपात् इत्यनुवर्तते। किरतौ लवने इत्यतः किरतौ इत्यनुवर्तते। सुट्कात् पूर्वः इति च सर्वमपि सूत्रमत्र अनुवर्तते। व्याख्याता कथयति चकारात् उपादिति समुच्चीयते, तदाह उपादितिः सूत्रार्थः द्रष्टव्यः मूले। उपात् प्रतेश्च किरतेः सुट् स्यात् हिंसायां। सम्यक्। उप इत्येतस्मात् प्रति इत्येतस्मात् च कृधातुः यः भवति तस्य सुडागमः भवति हिंसायां गम्यमानायाम्। एवं खलु। तर्हि उपस्किरति प्रतिस्किरति इति रूपद्वयं भवति। तदेव सुडागमविशेषः एव, तावदेव। अग्रे
धातुः भवति गृनिगरणे, परन्तु मम पाठे तत्र ह्रस्वत्वेन एव अयं धातुः श्रूयमाणः वर्तते। तत्र दीर्घः अस्ति वस्तुतः, नाम ऋवर्णः अस्ति तत्र, अतः किञ्चित् अवधानं कर्तव्यम्। गृनिगरणे व्याख्याता कथयति निगरणं भक्षणं सेट्, अयं सेट् वर्तते। अत्र कश्चन विशेषः अस्ति, सूत्रमुच्यते अचिविभाषा इत्यस्ति। अचिति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। विभाषा इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। सम्यक् कथयति ग्रोयनि इत्यतः ग्राह इत्यनुवर्तते। तद् षष्ठ्यन्तं। कृपोरोलः इत्यतः रोलः इति च अनुवर्तते। तदाह गिरतेरिति मूले सूत्रार्थः द्रष्टव्यः। गिरतेः रेफस्य, नाम गृ इति धातुः यः वर्तते तस्य यः रेफः तस्य लत्वं वा स्यादजादौ, नाम अजादिः प्रत्ययः यदा परतः भवति तस्य तदा गृ इत्यस्य यः इदादेशं विधाय यः रेफः लब्धः भवति तस्य रेफस्य स्थाने लत्वं भवति इत्यर्थः। तदाह गिरतेरिति एवमस्ति। न सूत्रार्थः दृष्टः एव। तर्हि अजादौ प्रत्यये परतः अयं विकल्पः अत्र अवगन्तव्यः। श इति भवत्येव खलु परतः, अतः श इत्यस्य अ अवशिष्यते, अतः लटि तावत् रूपद्वयम् आगमिष्यति सर्वत्रापि। एकं रेफयुक्तं रूपम्, एकं लकारयुक्तं रूपं। व्याख्याता कथयति अजादौ इति कथयति धातोः कार्यमुच्यमानं तत्प्रत्यये भवति इति परिभाषालब्धस्य प्रत्ययस्य अचाविशेषणात् तदादिविधिः। तेन गिरौ इत्यादौ न इति मृजेर्वृद्धिः इति सूत्रभाष्ये स्पष्टं। गिरौ इत्यत्रापि लत्वं स्यात् खलु इति विचारः अस्ति। अस्तु, भवतु नाम एवं। तर्हि मूले गिरति गिलति इति रूपद्वयं दत्तमस्ति। तर्हि गिरति गिरतः गिरन्ति, गिरसि गिरथः गिरथः, गिरामि गिरावः गिरामः लत्वपक्षे। गिलति गिलतः गिलन्ति, गिलसि गिलथः गिलथः, गिलामि गिलावः गिलामः, एवं खलु इत्यस्ति। तत्र लिटि रूपद्वयं प्रथमपुरुषस्य एकवचने। जगार जगाल, यतोहि अजादिः प्रत्ययः परतः भवति। द्विवचने अपि जगलतुः जगार जगाल इति प्रथमपुरुषस्य एकवचने, एवं खलु। द्विवचने अपि रूपद्वयं जगलतुः जगरतुः, लत्वयुक्तं रेफयुक्तं च। बहुवचने अपि जगलुः जगरुः इति एवं रूपाणि भविष्यन्ति। सम्यक्। एवं जगरिथ इथ ईकारः भवति, जगरिथ जगलिथ, एवं खलु। जगरथुः जगलथुः जगर जगल जगाल जगल जगर जगल, रूपचतुष्टयं भवति उत्तमपुरुषस्य एकवचने। जगलिव जगलिम जगरिव जगलिव जगरिम जगलिम, एवं खलु इति विशेषः। तद् मूलेपि उच्यमानमस्ति जगरिथ जगलिथ। अग्रे कथयति गरिता गलिता मूले, तत्रापि ब्रूतो वा इत्यपि भविष्यति। सम्यक्। अतः गरिता गलिता गरीता गलीता इत्येवं रीत्या एकस्मिन् वचने रूपचतुष्टयं भविष्यति। तर्हि आदौ वयं इटः दीर्घपक्षे रेफपक्षे च वदामः। गरीता गरीतारौ गरीतारः गरीतासि गरीतास्थः गरीतास्थः गरीतास्मि गरीतास्वः गरीतास्मः। इदानीम् इटः दीर्घपक्षे एव लत्वे सति वदामः गलीता गलीतारौ गलीतारः गलीतासि गलीतास्थः गलीतास्थः गलीतास्मि गलीतास्वः गलीतास्मः। सम्यक्। इदानीं दीर्घाभावपक्षे रत्वपक्षे गरिता गरितारौ गरितारः गरितासि गरितास्थः गरितास्थः गरितास्मि गरितास्वः गरितास्मः। लत्वपक्षे
गलिता गलितारो गलितारः गलितासि गलितास्थः गलितास्थ गलितास्मि गलितास्वः गलितास्मः। एवमेव लृटि अपि चत्वारि रूपाणि भविष्यन्ति। सम्यक्, अस्तु। तर्हि इटः दीर्घपक्षे रेफत्वस्य च पक्षे गरीष्यति गरीष्यतः गरीष्यन्ति गरीष्यसि गरीष्यथः गरीष्यथः गरीष्यामि गरीष्यावः गरीष्यामः। लत्वपक्षे गरीष्यति गरीष्यतः गरीष्यन्ति गरीष्यसि गरीष्यथः गरीष्यथः गरीष्यामि गरीष्यावः गरीष्यामः। ततः रेफत्वपक्षे इटः ह्रस्वपक्षे रेफत्वे च गरिष्यति गरिष्यतः गरिष्यन्ति गरिष्यसि गरिष्यथः गरिष्यथः गरिष्यामि गरिष्यावः गरिष्यामः। लत्वपक्षे गलिष्यति गलिष्यतः लत्वपक्षे ह्रस्वत्वे च, नाम इटः ह्रस्वत्वे च गलिष्यति गलिष्यतः गलिष्यन्ति गलिष्यसि गलिष्यथः गलिष्यथः गलिष्यामि गलिष्यावः गलिष्यामः। समीचीनं। लुटि रत्वपक्षे गिरतु गिरतात् गिरतां गिरन्तु गिरगिरतात् गिरतं गिरत गिराणि गिराव गिराम। लत्वपक्षे गिलतु गिलतात् गिलतां गिलन्तु गिलगिलतात् गिलतं गिलत गिलानि गिलाव गिलाम। लङि। रत्वपक्षे अगिरत् अगिरताम् अगिरन् अगिरः अगिरतम् अगिरत अगिरम् अगिराव अगिराम। लत्वपक्षे अगिलत् अगिलताम् अगिलन् अगिलः अगिलतम् अगिलत अगिलम् अगिलाव अगिलाम। विधिलिङ्गि रत्वपक्षे गिरेत गिरेतां गिरेयुः गिरेः गिरेतं गिरेत गिरेयं गिरेव गिरेम। लत्वपक्षे गिलेत गिलेतां गिलेयुः गिलेः गिलेतं गिलेत गिलेयं गिलेव गिलेम गिलेयं गिलेव गिलेम। एवम्। आश्रलिङ्गे तु अजादिपरकत्वाभावात् लत्वं न भवति। अतः गीर्यात् गीर्यास्तां गीर्यासु गीर्याः गीर्यास्तां गीर्यास्त गीर्यासं गीर्यास गीर्यासं गीर्यास्म इत्येवम् एव रूपाणि भवन्ति। गील्यात् इत्यादीनि तु न भवन्ति। आम्। तत्र लुङि रत्वपक्षे अगारीद अगारिष्टाम् अगारिषुः अगारीः अगारिष्टम् अगारिष्ट अगारिषम् अगारिष्व अगारिष्म। लत्वपक्षे अगालीद अगालिष्टाम् अगारिषुः अगालीः अगालिष्टम् अगारिष्ट अगारिषम् अगारिष्व अगारिष्म। लृङि तत्र रत्वे रत्वे अपि च इटः दीर्घत्वपक्षे अगरीष्यत् अगरीष्यताम् अगरीष्यन् वृतो वा इति स्मरामः। एवं खलु। अगरीष्यः अगरीष्यतम् अगरीष्यथ अगरीष्यम् अगरीष्याव अगरीष्याम। लत्वपक्षे दीर्घे च लत्वदीर्घत्वपक्षे अगलीष्यत अगलीष्यताम् अगलीष्यन् अगलीष्यः अगलीष्यतम् अगलीष्यत अगलीष्यम् अगलीष्याव अगलीष्याम। सम्यक्। इदानीम् अग्रे इटः पक्षे नैव रत्वे इटः च ह्रस्वपक्षे अगरिष्यत् अगरिष्यताम् अगरिष्यन् अगरिष्यः अगरिष्यतम् अगरिष्यत अगरिष्यम् अगरिष्याव अगरिष्याम। ह्रस्वत्वे सति लत्वपक्षे इटः ह्रस्वत्वे सति लत्वपक्षे अगलिष्यत् अगलिष्यताम् अगलिष्यन् अगलिष्यः अगलिष्यतम् अगलिष्यत अगलिष्यम् अगलिष्याव अगलिष्याम इति इमानि रूपाणि लृङ् लकारे च भवन्ति। समीचीनम्। अग्रे धातुः वर्तते दृङ् आदरे आदरार्थकः अग्रिमः धातुः भवति। इत्यस्ति। तत्र एकक्षणं किं कथयति मूले व्याख्याता अपि अत्र कथयति। दृङ् आदरे ह्रस्वान्तोऽयम् अनिट् आद्रियते इति कथयति। रिङ् इङ् अर्थात् रिङ् षेग् लिङ्षु अपि च अचिष्णुधातुः योर्यम् इति भावः। तर्हि ङित् अस्ति, अतः अनुदात्तङ्गितात्मनोदित्यनेन आत्मनोदित्वं भवति। अतः आद्रियते आद्रियेते आद्रियन्ते। ततः आङ् उपसर्गपूर्वकतया प्रयोगः भवति। आद्रियते आद्रियेते आद्रियन्ते आद्रियसे आद्रियेथे आद्रियध्वे आद्रिये आद्रियावहे आद्रियामहे। सम्यक्।
ततः लिट् लकारः अग्रे भवति खलु, तस्य रूपं मूले दत्तमस्ति आदद्रे इति। मध्यमपुरुषस्यापि एकं दत्तमस्ति आददृशे, अन्यानि रूपाणि वदामः। आदद्रे आदद्राते आदद्रिरे आददृशे आदद्राते आददृभ्ये आददृभ्ये विभाषेटः इति स्मर्तव्यम्। आदद्रे आदद्रिवहे आदद्रिमहे लुटि। लुटः रूपं दत्तमस्ति मूले आदर्ता आदर्ता आदर्तारौ आदर्तारः आदर्तासे आदर्तासाथे आदर्ताध्वे आदर्ताहे आदर्तास्वहे आदर्तास्महे। सम्यक्। लटि नैव, अग्रे लृट् लकारः भवति खलु, आदरिष्यते इत्युक्तं। व्याख्याता तत्र कथयति ऋद्धनोः सेति इटं मत्वा आदरिष्यते आदरिष्यते आदरिष्येते आदरिष्यन्ते आदरिष्यसे आदरिष्येते आदरिष्यध्वे आदरिष्ये आदरिष्यावहे आदरिष्यामहे। अग्रे लोट् लकारः भवति, अतः तत्र आद्रियताम् आद्रियेताम् आद्रियन्ताम् आद्रियस्व आद्रियेथाम् आद्रियध्वम् आद्रियै आद्रियावहै आद्रियामहै लङि। तत्र आद्रियता अडागमः भविष्यति सवर्णदीर्घः, ततः आद्रियता आद्रियताम् आद्रियन्ता नैव लङि खलु, आद्रियता आद्रियेताम् आद्रियन्ता आद्रियथाः आद्रियेथाम् आद्रियध्वम् आद्रिये आद्रियावहि आद्रियामहि विधिङि। आद्रियेता आद्रियेयाताम् आद्रियेरन् आद्रियेथाः आद्रियेयाथाम् आद्रियेध्वम् आद्रियेया आद्रियेवहि आद्रियेमहि। आशीर्लिङि आदृशीष्ट आदृशीय मूले दत्तमस्ति खलु, आदृशीष्ट व्याख्याता कथयति उश्च इति कित्वान् नौणः आदृशीष्ट आदृशीयास्ताम् आदृशीरन् आदृशीष्ठाः आदृशीयास्थाम् आदृशीध्वम् आदृशीय आदृशीवहि आदृशीमहि। सम्यक् इति आशीर्लिङि। लुङि रूपं दत्तमस्ति आदृता, तत्र व्याख्याता कथयति ह्रस्वादङ्गात् इति सलोपः। आदृशाताम् इति अपरमपि रूपं दत्तमस्ति मूले, द्विवचनस्थं सर्वाणि वदामः। आदृता आदृशाताम् आदृशता आदृथाः आदृशाथाम् आदृध्वम् आदृशि आदृष्वहि आदृष्महि। सम्यक्। लृङ् लकारे आदरिष्यता आदरिष्येताम् आदरिष्यन्ता आदरिष्यथाः आदरिष्येथाम् आदरिष्यध्वम् आदरिष्ये आदरिष्यावहि आदरिष्यामहि इति इमानि च रूपाणि तत्र भवन्ति। सम्यक्। ततः अग्रे धातुः भवति धृङ् अवस्थानार्थकः अयं धातुः भवति। आत्मनेपदी एव अयमपि धातुः भवति। ध्रियते ध्रियेते ध्रियन्ते ध्रियसे ध्रियेथे ध्रियध्वे ध्रिये ध्रियावहे ध्रियामहे। सम्यक्। लिटि दध्रे खलु, दध्रे दध्राते दध्रिरे दध्रिषे दध्राथे दध्रिध्वे दध्रिड्भे दध्रे दध्रिपहे दध्रिमहे। लुटि धर्ता धर्तारो धर्तारः धर्तासि धर्तास्थः धर्तास्थ धर्तास्मि धर्तास्वः धर्तास्मः। लृटि धरिष्यते धरिष्येते धरिष्यन्ते धरिष्यसे धरिष्येथे धरिष्यध्वे धरिष्ये धरिष्यावहे धरिष्यामहे। लोटि ध्रियतां ध्रियेतां ध्रियन्तां ध्रियस्व ध्रियेथां ध्रियध्वम् ध्रियै ध्रियावहै ध्रियामहै। लङि अध्रियता अध्रियेताम् अध्रियन्ता अध्रियथाः अध्रियेथाम् अध्रियध्वम् अध्रिये अध्रियावहि अध्रियामहि। विधिङि ध्रियेत ध्रियेयातां ध्रियेरन् ध्रियेथाः ध्रियेयाथां ध्रियेध्वम् ध्रियेय ध्रियेवहि ध्रियेमहि। आशीर्लिङि धृषीष्ट धृषीयास्तां धृषीष्ट धृषीयास्तां धृषीरन् धृषीष्ठाः धृषीयास्तां धृषीध्वम्
धृषीय धृषीवहि धृषीमहि लृङि अधृता क्षन्तव्य लुङि अधृता अधृषाताम् अधृषता अधृताः अधृषाताम् अधृष्ठम् अधृषि अधृष्वहि अधृष्महि लृङि अधरिष्यता अधरिष्यताम् अधरिष्यन् अधरिष्यत्थाः अधरिष्यथाम् अधरिष्येथाम् अधरिष्यध्वम् अधरिष्ये अधरिष्यावहि अधरिष्यामहि। सम्यक्। इदानीम् अग्रे कथयति व्याख्याता प्रच्छज्ञीप्सायामिति मूले उच्यते अथ परस्मैपदिनः षोडश। इतः अग्रे षोडश धातवः परस्मैपदिनः अस्माभिः पठ्यन्ते। समीचीनम्। ततः अग्रे ज्ञातुम् इच्छा जीप्सा नाम का इति कथयति। ज्ञपदधातोः सन्नन्तः प्रयोगः जीप्सा इति भवति, एवं खलु। अनिडयम् इति कथयति। प्रच्छज्ञीप्सायां ततः पृच्छति, एवं खलु कथयति। शस्य ङित्वात् ग्रहिज्या वै प्रतिपष्टिति रेफस सम्प्रसारणमृकारः पूर्वरूपं चेति भावः। अतः पृच्छति पृच्छतः पृच्छन्ति पृच्छसि पृच्छतः पृच्छतः पृच्छामि पृच्छावः पृच्छामः। लीटः कानिचन रूपाणि मूले उक्तानि सन्ति। प्रथमपुरुषस्य तु पप्रच्छ इत्युक्तं, द्विवचने पप्रच्छतुः इत्युक्तं। तत्र व्याख्याता कथयति संयोगात् परत्वेन कित्वाभावान् सम्प्रसारणमिति भावः इति। ततः कथयति भारद्वाजनियमात् थलि वेडिति मत्वा आह पप्रच्छितपपृष्ठ अस्तु। तर्हि पप्रच्छतुः इति द्विवचने, बहुवचने किं पप्रच्छुः, मध्यमपुरुषस्य एकवचने कथयति पप्रच्छितः पप्रष्ठ कथयति। पप्रष्ठ इत्यत्र व्याख्याता कथयति इडभावपक्षे व्रश्चादिना छस्य शः थस्य ष्ठुत्वेन ठ इति भावः। सम्यक्। द्विवचने पप्रच्छतुः, बहुवचने पप्रच्छ, उत्तमपुरुषस्य एकवचने पप्रच्छ पप्रच्छिव पप्रच्छिम। पप्रच्छिव इति व्याख्यात्र रूपमेकं प्रदत्तं वर्तते। ततः पृष्टेति मूले लुटः रूपम् उक्तम् अस्ति खलु, पृष्टा। सम्यक्। तत्र व्याख्याता कथयति छस्य व्रश्चेति नाम व्रश्चेत्यादिना शः तकारस्य ष्टुत्वेन टः न च शस्य असिद्धत्वात् पूर्वं तुकि ततः छस्य षत्वे ष्टुत्वयोः प्रट्टष्टेति स्यादिति वाच्यं कथयति। व्रश्चेति सूत्रे सतुक्कस्य छस्य ग्रहणात्, एवं खलु। सतुक्कस्य छस्य ग्रहणं क्रियते भ्राजच्छशांशः इत्यत्र। अतः प्रकृतेः शस्य शकारस्य नाम षत्वस्य असिद्धत्वात् पूर्वं तु भवति। ततः षत्वे नाम अनिष्टं रूपं प्रटुष्ट इति रूपं भवति इति न शङ्कनीयं, तत्र युक्तिः दर्शिता सिद्धान्तपूर्वकथया। अस्तु। पृष्टा पृष्टारो पृष्टारः पृष्टासि पृष्टास्थः पृष्टास्थ पृष्टास्मि पृष्टास्वः पृष्टास्मः। ततः लृटि प्रक्ष्यति इति रूपं मूले अस्ति। अन्यानि च रूपाणि वयं कथयामः। प्रक्षति प्रक्षतः प्रक्षन्ति प्रक्षसि प्रक्षथः प्रक्षथः प्रक्षयामि प्रक्षयावः प्रक्षयामः। लोटि पृच्छतु पृच्छतात् पृच्छतां पृच्छन्तु पृच्छ पृच्छतात् पृच्छतं पृच्छत पृच्छानि पृच्छाव पृच्छामः पृच्छाम। लङि अपृच्छत् अपृच्छताम् अपृच्छन् अपृच्छः अपृच्छतम् अपृच्छत अपृच्छम् अपृच्छाव अपृच्छाम। विधिनि पृच्छेत् पृच्छेतां पृच्छेयुः पृच्छेः पृच्छेतं पृच्छेत पृच्छेयं पृच्छेव पृच्छेम। आशीर्लिङि पृच्छात् पृच्छास्तां पृच्छासुः पृच्छाः पृच्छास्तं पृच्छास्त पृच्छासं पृच्छास्व पृच्छास्म। सम्यक्। ततः
इति आशीर्णलकारः वृत्तः खलु लुङः रूपं मूले दत्तमस्ति एकम् अप्राक्षीत् वदवरजलन्तस्य आचाः इत्यनेन वृद्धिः अत्र द्रष्टव्या तदेव छत्वं षत्वम् इत्यादिकमपि भविष्यत्येव ततः प्रकृते कथं रूपाणि अप्राक्षित् अप्राष्णाम् अप्राक्षुः अप्राक्षिः अप्राष्टम् अप्राष्ट अप्राक्षम् अप्राक्ष्व अप्राक्ष्म इति इमानि रूपाणि भवन्ति लृङि तु अप्रक्षत् अप्रक्षताम् अप्रक्षन् अप्रक्षः अप्रक्षतम् अप्रक्षत अप्रक्ष्यम् अप्रक्ष्याव अप्रक्ष्याम इति इमानि भवन्ति रूपाणि सम्यक् अग्रे कथयति वृत् किरादयो वृत्ताः व्याख्याता कथयति न चैवं सति किरश्च पञ्चभ्यः इत्यत्र पञ्चग्रहणं व्यर्थं किरादीनां पञ्चत्वादिवाच्यं तस्य वृदादिभ्यः सार्वधातुके इत्युत्तरार्थत्वात् कस्य पञ्चग्रहणस्य इति भावः अस्तु भवतु नाम अधुना अग्रिमं वयं धातुमत्र पठामः सृजविसर्गे इत्यस्ति व्याख्याता कथयति अनिट् सृजति कथं रूपाणि सृजति सृजतः सृजन्ति सृजसि सृजतः सृजतः सृजामि सृजावः सृजामः ततः अग्रे लिटि भवति ससर्ज ससृजतुः एवं खलु बहुवचने ससृजुः व्याख्याता कथयति अजन्ताकारवत्वाभावे अपि विभाषा सृजिदृशोर्झल्यमकिति इति थलि वेट् इति मत्वा आह ससर्जित सस्रष्ट अग्रे कथयति इडभावे वृश्चवृश्चिति जस्य षः थस्य ष्टुत्वेन ठः पित्वेन अकित्वात् सृजिदृशोर्झल्यमकिति इति अमागम इति भावः सम्यक् तर्हि मध्यमपुरुषस्य एकवचने एवं रूपाणि द्विवचने ससृजथुः बहुवचने ससृज उत्तमपुरुषे ससर्ज ससृजिव ससृजिम इति इमानि रूपाणि भवन्ति ससृजिविति व्याख्याता कथयन्नस्ति सम्यक् मूले अपि उक्तमेव विभाषा सृजिदृशोः झल्यमकिति ससर्जित सस्रष्ट इति अस्तु लुटि रूपाणि वदामः स्रष्टा स्रष्टारौ स्रष्टारः स्रष्टासि स्रष्टास्थः स्रष्टास्थः स्रष्टास्मि स्रष्टास्वः स्रष्टास्मः लृटि कथयति स्रक्ष्यति स्रक्षतः स्रक्षतः स्रक्ष्यन्ति स्रक्ष्यसि स्रक्षतः स्रक्षतः स्रक्ष्यामि स्रक्ष्यावः स्रक्ष्यामः सम्यक् ततः अग्रे लोट्लकारः भवति तत्र सृजतु सृजतात् सृजतां सृजन्तु सृज सृजतात् सृजतं सृजत सृजानि सृजाव सृजाम लङि असृजत् असृजताम् असृजन् असृजः असृजतम् असृजत असृजम् असृजाव असृजाम विधिनि सृजेत् सृजेतां सृजेयुः सृजेः सृजेतं सृजेत सृजेयं सृजेव सृजेम आशीर्लिङि सृज्यात् सृज्यास्तां सृज्यासुः सृज्याः सृज्यास्तं सृज्यास्त सृज्यासं सृज्यास्व सृज्यास्म सम्यक् अग्रे किं कथयति व्याख्याता स्रक्ष्यति सृजिदिशोर्झल्यमिति अमागमः सृजेत् सृज्यात् अस्राक्षीत् इति कथयति अस्तु अस्राक्षीत् अस्राष्टाम् अस्राक्षुः एवं खलु अस्राक्षिः अस्राष्टम् अस्राष्टा अस्राक्षम् अस्राक्ष्व अस्राक्ष्म लृङि असृक्षत् असृक्षताम् असृक्षन् असृक्षः असृक्षतम् असृक्षत असृक्ष्यम् असृक्ष्याव असृक्ष्याम इति इमानि भवन्ति तत्र रूपाणि अग्रे अग्रिमं धातुम् अधुना वयं पठिष्यामः तत्र मूलं यदि पश्यामः तर्हि तत्र टुमस्जो शुद्धौ इत्यस्ति
मस्जोषुद्धु टु इत्यस्य आदिनीटुडवः इत्यनेन इति संज्ञा भवति। ओकारस्य उपदेशे जनुनासिक इत्यनेन च इति संज्ञा भवति। मस्ज् इति अवशिष्यते। ट्वित्करणं तु ट्वितोऽथुच इत्येतदर्थम्। ओदित्करणं च ओदितश्च इत्येतदर्थं। तत्सर्वं गच्छता कालेन अग्रे प्रयोजनं स्फुटं भविष्यति। व्याख्याता कथयति मज्जति इति नाम मूले लटः एकं रूपं दत्तमस्ति खलु मज्जति। तत्र कथयन्नस्ति सस्यश्चुत्वेन शः स मस्ज इत्यत्र धातौ यः सकारः वर्तते तस्य जष्ट्वेन ज इति भावः। मज्जति मज्जतः मज्जन्ति मज्जसि मज्जथः मज्जतः मज्जामि मज्जावः मज्जामः लिटि ममज्ज इति रूपं दत्तमस्ति। तर्हि कथं रूपाणि ममज्ज ममज्जतुः ममज्जुः। मध्यमपुरुषे कश्चन विशेषः उच्यमानः अस्ति। व्याख्याता कथयति ममङ्क्थ ममज्जित इति इटः पक्षे रूपं मूले दृश्यते परन्तु ममङ्क्थ इति ततः पूर्वं प्रदत्तं वर्तते। कथयति मस्जेर्द्वित्वे हलादिशेषे ममस्जित्थ इति स्थिते स्कोः संयोगाद्योरन्तजिति सकारलोपे ममजित्थ इति स्थिते जस्य कुत्वेन गकारे मस्जिनशोर्झल्यमगिरि इति नुमि तस्य अनुस्वारे तस्य परसवर्णकारः गस्य चर्त्वेन क इति बोध्यं ममङ्क्थ इति रूपं भवति। तदेव मूले उक्तं मस्जिनशोर्झल् इति नुम्। तत्र अग्रे कथयति व्याख्याता यद्यपि अकारात् परत्र नुमि सत्यपि इदं सिद्ध्यति तथापि अन्त्यात् पूर्वः नुमि इति नुम् इत्यस्य मग्न इत्यादौ न लोपः फलम् अन्यथा उपधात्वाभावान् नस्य लोपो न स्यात् इति भावः। एवं खलु। अस्तु मूले इतोपि उक्तं खलु मस्जेः अन्त्यात् पूर्वो नुं वाच्याः संयोगादिलोपः इत्यपि अवगन्तव्यं। तत्सर्वं व्याख्यात्रा तत्र उक्तमेव। वार्तिकं साक्षात् नोक्तं परन्तु तस्य भावः अथवा तद् वार्तिकेन उक्ता या प्रक्रिया अथवा यः विषयः सः प्रतिपादित एव। अतः ममङ्क्थ ममज्जिथ द्विवचने ममज्जथुः बहुवचने ममज्ज उत्तमपुरुषे ममज्ज ममज्जिव ममज्जिम इति इमानि रूपाणि तत्र भवन्ति। लुटि तत्र मङ्क्ता इति रूपं दत्तमस्ति। व्याख्याता कथयति एवं मङ्क्तेति मङ्क्ता मङ्क्तारो मङ्क्तारः मङ्क्तासि मङ्क्तास्थः मङ्क्तास्थः मङ्क्तास्मि मङ्क्तास्वः मङ्क्तास्मः। तदनन्तरं दृढि मङ्क्षति मङ्क्षतः मङ्क्षन्ति मङ्क्षति। व्याख्याता कथयन्नस्ति मङ्क्षति इत्यत्र तु सस्यषत्वं विशेषः। एवं खलु। अतः मङ्क्षति मङ्क्षतः मङ्क्षन्ति मङ्क्षसि मङ्क्षथः मङ्क्षथः मङ्क्ष्यामि मङ्क्ष्यावः मङ्क्ष्यामः। लोटि मज्जतु मज्जतात् मज्जतां मज्जन्तु मज्जमज्जतात् मज्जतं मज्जत मज्जानि मज्जाव मज्जामः। लङि अमज्जत् अमज्जताम् अमज्जन् अमज्जः अमज्जतम् अमज्जत अमज्जम् अमज्जाव अमज्जामः। विधिलिङि मज्जेत् मज्जेतां मज्जेयुः मज्जेह मज्जेतं मज्जेत मज्जेयं मज्जेव मज्जेम। शीर्लिङि मज्ज्यात् मज्ज्यास्तां मज्ज्यासुः मज्ज्याः मज्ज्यास्तं मज्ज्यास्त मज्ज्यासं मज्ज्यास्व मज्ज्यास्म। सम्यक्। लुङि तावत् अमांक्षुः इति बहुवचनस्य एकं रूपं मूले प्रदत्तं दृश्यते। अस्तु अमांक्षीत् अमाङ्क्ताम् अमांक्षुः अमांक्षीः अमाङ्क्तम् अमाङ्क्त अमांक्षम् अमांक्ष्व अमांक्ष्म। एवं खलु। वदोरजहलन्तस्य आजहित्येन हलन्तलक्षणवृद्धिः भवति। नाम तिपि अटि चिलीचिलेः सिचि ईडागमे नूमि च सति इत्यादिकं सर्वं कृत्वा इमानि रूपाणि सिद्ध्यन्ति अमांक्षीत् इत्यादीनि इति भावः। लृङि
अमङ्क्षत् अमङ्क्षताम् अमङ्क्षन् अमङ्क्षः अमङ्क्षतम् अमङ्क्षत अमङ्क्षम् अमङ्क्ष्याव अमङ्क्ष्याम इति टुमस्जो शुद्धौ इति धातोः विशेषः भवति। अपि च अकर्मक एव अयमपि धातुः। अस्तु, ततः अग्रे रुजो इति धातुः दृश्यते। व्याख्यातकथे रुजो भङ्गे इत्यारभ्य विच्छगतौ इत्यतः प्रागनिटः। अस्तु, तत्र लटि तावत् रुजति रुजतः रुजन्ति रुजसि रुजथः रुजथः रुजामि रुजावः रुजामः। लिटि रुरोज रुरुजतुः रुरुजुः रुरोजिथ रुरुजथुः रुरुज रुरोज रुरुजिव रुरुजिम। लुटि रोक्ता इति रूपं मूले दत्तमस्ति। रोक्ता यतोहि अनिट् खलु। रोक्ता रोक्तारो रोक्तारः रोक्तासि रोक्तास्थः रोक्तास्थः रोक्तास्था रोक्तास्मि रोक्तास्वः रोक्तास्मः। लृटि रोक्षति रोक्षतः रोक्षन्ति रोक्षसि रोक्षथः रोक्षथः रोक्ष्यामि रोक्ष्यावः रोक्ष्यामः। लोटि रुजतु रुजतात् रुजतां रुजन्तु रुज रुजतात् रुजतं रुजतु रुजानि रुजाव रुजाम। लङि अरुजत् अरुजताम् अरुजन् अरुजः अरुजतम् अरुजता अरुजम् अरुजाव अरुजाम। विधिनि रुजेत् रुजेतां रुजेयुः रुजेः रुजेतं रुजेत रुजेयं रुजेव रुजेम। आशीर्लिङि रुज्जात् रुज्जास्तां रुज्जासुः रुज्जाः रुज्जास्तं रुज्जास्थ रुज्जासं रुज्जास्व रुज्जास्म। लुङि अरौक्षीत् अरौक्षीत् अरौक्ताम् अरौक्षुः मूले दत्तमस्ति खलु। रोक्षति दत्तं, ततः अरौक्षीत् अरौक्ताम् इति रूपद्वयं दत्तमस्ति। अरौक्षीत् अरौक्ताम् अरौक्षुः अरौक्षिः अरौक्तम् अरौक्त अरौक्ष्म अरौक्ष्व अरौक्ष्म। लृङि अरोक्षत् अरोक्षताम् अरोक्षन् अरोक्षः अरोक्षतम् अरोक्षत अरोक्ष्यम् अरोक्षाव अरोक्ष्याम इति इमानि रूपाणि भवन्ति। अग्रे धातुः वर्तते भुजो कौटिल्यार्थकः अयं धातुः भवति। कथयति रुजिवत् नाम अस्य रूपाणि रुजि धातुवदेव भवन्ति, भेदो नास्ति इति भावः। अस्तु, वदामः रूपाणि। लटि भुजति भुजतः भुजन्ति भुजसि भुजत्थः भुजतः भुजामि भुजामि भुजावः भुजामः एवं खलु। लिटि बुभोज बुभुजतुः बुभुजुः बुभोजिथ बुभुजथुः बुभुज बुभोज बुभुजिव बुभुजिम। लुटि भोक्ता भोक्तारो भोक्तारः भोक्तासि भोक्तास्थः भोक्तास्थः भोक्तास्मि भोक्तास्वः भोक्तास्मः। लृटि भोक्ष्यति भोक्ष्यतः भोक्ष्यन्ति भोक्ष्यसि भोक्ष्यथः भोक्ष्यथः भोक्ष्यामि भोक्ष्यावः भोक्ष्यामः। लोटि भुजतु भुजतात् भुजतां भुजन्तु भुज भुजतात् भुजतं भुजत भुजानि भुजाव भुजाम। लङि अभुजत् अभुजताम् अभुजन् अभुजः अभुजतम् अभुजत अभुजम् अभुजाव अभुजाम। विधिनि भुजेत् भुजेतां भुजेयुः भुजेः भुजेतं भुजेत भुजेयं भुजेव भुजेम। आशीर्लिङि भुज्यात् भुज्यास्तां भुज्यासुः भुज्याः भुज्यास्तं भुज्यास्त भुज्यासं भुज्यास्व भुज्यास्म। लुङि अभौक्षीत् अभौक्षीत् अभौक्ताम् अभौक्षुः अभौक्षीः अभौक्तम् अभौक्त अभौक्षम् अभौक्ष्व अभौक्ष्म। लृङि अभोक्षत् अभोक्षताम् अभोक्षन् अभोक्ष्यः अभोक्षतम् अभोक्षत अभोक्ष्यम् अभोक्ष्याव अभोक्ष्याम। सम्यक्। ततः अग्रे धातुः भवति क्षुप स्पर्शे स्पर्शार्थकः अयं धातुः भवति। मूले रूपद्वयमस्य दत्तमस्ति। लुटः एकं दत्तमस्ति क्षोप्ता, लुङः एकं दत्तमस्ति अछौप्सीत। अन्यानि च रूपाणि वयं वदिष्यामः। लिटि क्षुपति क्षुपतः क्षुपन्ति क्षुपसि क्षुपथः क्षुपथः क्षुपामि क्षुपावः क्षुपामः इति लटि। लिटि चुच्छोप चुच्छुपतुः चुच्छुपुः चुच्छोपिथ चुच्छुपथुः चुच्छुप चुच्छोप चुच्छुपिव चुच्छुपिम। सम्यक्। लुटि छोप्ता छोप्तारौ छोप्तारः छोप्तासि छोप्तास्थः छोप्तास्थः छोप्तास्मि छोप्तास्वः छोप्तास्मः। लृटि
छोप्स्यति छोप्स्यत्तः छोप्स्यन्ति छोप्स्यसि छोप्स्यथः छोप्स्यथः छोप्स्यामि छोप्स्यावः छोप्स्यामः। लोटि छुपतु छुपतात् छुपतां छुपन्तु छुप छुपतात् छुपतं छुपत छुपानि छुपाव छुपाम। लङि अच्छुपत् अच्छुपताम् अच्छुपन् अच्छुपः अच्छुपतम् अच्छुपत अच्छुपम् अच्छुपाम अच्छुपाम। विधिलिङि छुपेत् छुपेतां छुपेयुः छुपेः छुपेतं छुपेत छुपेयं छुपेव छुपेम। आशीर्लिङि छुप्यात् छुप्यास्तां छुप्यासुः छुप्याः छुप्यास्तं छुप्यास्त छुप्यासं छुप्यास्व छुप्यास्म। लुङि अच्छौप्सीत् अच्छौप्सीत् अच्छौप्ताम् अच्छौप्सुः अच्छौप्सीः अच्छौप्तम् अच्छौप्त अच्छौप्सम् अच्छौप्सा अच्छौप्स्व अच्छौप्स्म। लृङि अच्छोप्स्यत् अच्छोप्स्यताम् अच्छोप्स्यन् अच्छोप्स्यः अच्छोप्स्यतम् अच्छोप्स्यत अच्छोप्स्यम् अच्छोप्स्याव अच्छोप्स्याम इति इमानि रूपाणि भवन्ति। अग्रे धातुः अस्ति रुषरिषहिंसायां तालव्यान्तौ रोष्टा रोक्ष्यति इति रूपद्वयं दत्तमस्ति। अस्तु आदौ रुषा इति धातोः रूपाणि वदामः। तत्र रुषति रुषतः रुषन्ति रुषसि रुषथः रुषतः रुषामि रुषावः रुषामः। लिटि रुरोष रुरुषतुः रुरुषुः रुरोषिथ रुरुषथुः रुरुष रुरोष रुरुषिव रुरुषिम। ततः लृटि रोष्टा रोष्टारो रोष्टारः रोष्टासि रोष्टास्थः रोष्टास्थः रोष्टास्मि रोष्टास्वः रोष्टास्मः। लृटि रोक्षति रोक्षतः रोक्षन्ति रोक्षसि रोक्षथः रोक्षथः रोक्ष्यामि रोक्ष्यावः रोक्ष्यामः। लोटि रुषतु रुषतात् रुषतां रुषन्तु रुष रुषतात् रुषतं रुषत रुषानि रुषाव रुषाम। लङि अरुषत् अरुषताम् अरुषन् अरुषः अरुषतम् अरुषत अरुषम् अरुषाव अरुषाम। विधिलिङि रुषेत् रुषेतां रुषेयुः रुषेः रुषेतं रुषेत रुषेयं रुषेव रुषेम। आशीर्लिङि रुष्यात् रुष्यास्तां रुष्यासुः रुष्याः रुष्यास्तं रुष्यास्त रुष्यासं रुष्यास्व रुष्यास्म। सम्यक्। ततः लुङि तत्र अरुक्षत् अरुक्षताम् अरुक्षन् अरुक्षः अरुक्षतम् अरुक्षत अरुक्षम् अरुक्षाव अरुक्षाम। अनिट् खलु धातुः अतः शलयुतः निडः क्षः इति चिलेः क्षः। लृङि अरोक्षत् अरोक्षताम् अरोक्षन् अरोक्षः अरोक्षतम् अरोक्षत अरोक्ष्यम् अरोक्ष्याव अरोक्ष्याम इति इमानि रूपाणि भवन्ति। सम्यक्। ततः रिषधातोः रूपाणि द्रष्टव्यानि। रिषति रिषतः रिषन्ति रिषसि रिषथः रिषथः रिषामि रिषावः रिषामः। अपि च लिटि रिरेश रिरिषतुः रिरिषुः रिरेषिथ रिरिषथुः रिरिष रिरेश रिरिषिव रिरिषिम। लुटि रेष्टा रेष्टारो रेष्टारः रेष्टासि रेष्टास्थः रेष्टास्थ रेष्टास्मि रेष्टास्वः रेष्टास्मः। सम्यक्। लोटि रिषतु रिषतात् रिषतां रिषन्तु रिष रिषतात् रिषतं रिषत रिषानि रिषाव रिषाम। लङि अरिषत् अरिषताम् अरिषन् अरिषः अरिषतम् अरिषत अरिषम् अरिषाव अरिषाम। विधिलिङि रिषेत् रिषेतां रिषेयुः रिषेः रिषेतं रिषेत रिषेयं रिषेव रिषेम। आशीर्लिङि ऋष्यात् ऋष्यास्तां ऋष्यासुः ऋष्याः ऋष्यास्तं ऋष्यास्त ऋष्यासं ऋष्यास्व ऋष्यास्म। लङि अरिक्षत् नैव लुङि अरिक्षत् अरिक्षताम् अरिक्षन् अरिक्षः अरिक्षतम् अरिक्षत अरिक्षम् अरिक्षाव अरिक्षाम। लृङि अरेक्षत् अरेक्षताम् अरेक्षन् अरेक्षः अरेक्षतम् अरेक्षत अरेक्ष्यम् अरेक्ष्याव अरेक्ष्याम इति इमानि रूपाणि भवन्ति। सम्यक्। ततः अग्रिमः धातुः दृश्यते लीश इति। अस्य धातोः रूपाणि अथवा लीश इति धातोः आरभ्य वयम् अग्रिमे पाठे पठिष्यामः। व्याख्यायामपि के विचाराः अग्रे सन्ति तान् विचारान् अपि अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते।
मङ्गलं कुर्मः। श्रौत्रार्हन्ति जनिर्गुणैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च तुदादिप्रकरणस्यास्य अस्माकं क्रमे अष्टम एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।